श्रीवामनस्तोत्रम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अद्यापि द्वारपालोऽयो बलेर्भक्तिवशः प्रभुः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अद्यापि द्वारपालोऽयो बलेर्भक्तिवशः प्रभुः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। अद्यापि द्वारपालोऽयो बलेर्भक्तिवशः प्रभुः। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्। पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत्। वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्।
अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत्
वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनम् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालोयो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पयोव्रतस्य माहात्म्यं दर्शितुं यो ह्यवातरत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अहं भक्तवशोऽस्मि तद्दर्शितुं योदिते सुतः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् पद्भ्यां व्याप्तं हि त्रैलोक्यं माहात्म्यं स्वं व्यदर्शयत् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् महत्त्वेऽपि महान्यद्वद्दणीयानयो वणीयसः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्
बलिर्यस्य कृपापात्रः कृत्वैवात्मनिवेदनं वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणं दर्शितं येन सुप्रीत्या श्रेष्ठमात्मनिवेदनं वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम् अद्यापि द्वारपालो यो बलेर्भक्तिवशः प्रभुः वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणं निर्गुणे निष्क्रियो यो हि सगुणस्य क्रियोऽपि सन् वन्दे तं सच्चिदानन्दं वामनं विष्णुरूपिणम्।